ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। गणानां त्वा गणपतिकुं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। ॐ श्रीमहागणपतये नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्मा तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां विशदे भवरोगिणां नितये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। सद्गुरुचरणारविन्दाभ्यां नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ब्रह्ममेतु मां मधुमेतु मां ब्रह्ममेव मधुमेतु मां। यास्ते सोम प्रजावत्सोऽभिसो अहं दुष्स्वप्नहन्दुरुष्वः। यास्ते सोमः प्राणागस्ताञ्जुहोमि त्रिसुपर्णमयाचितं ब्राह्मणाय दद्यात्। ब्रह्महत्यां वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुपर्णं पठन्ति ते सोमं प्राप्नुवन्ति। आसहस्रात् पङ्क्तिं पुनन्ति। ॐ ब्रह्ममेधया मधुमेधया ब्रह्ममेव मधुमेधया। अद्यानो देवसवितः प्रजावत्सावे सौभगम् परादुष्स्वप्नियगुं सुव। विश्वानि देवसवितः दुरितानि परासुव यद्भद्रं तन्म आसुव। मधुवातारतायते मधुक्षरन्ति सिन्धवः माद्वेर्नः सन्तोषधीः। मधुनक्तमुदोषसि मधुवत्पार्थिवकुं रजः। मधुद्यौरस्तु नः पिता। मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः। माद्वीर्गावो भवन्तु नः। यैमन्त्रिसुवर्णमयाचितं ब्राह्मणाय दद्यात्। भ्रूणहत्यां वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुवर्णं पठन्ति ते सोमं प्राप्नुवन्ति। आसहस्रात् पङ्क्तिं पुनन्ति। ॐ ब्रह्ममेधवा मधुमेधवा ब्रह्ममेव मधुमेधवा। ब्रह्मादेवानां पदवीः कवीनां ऋषिर्विप्राणां महिषो मृगाणां श्येनो गृध्राणागुस्वदितिर्वनानागुं सोमः पवित्रमत्येति रेभन्। हगुंसः वेदिशदतिथिर्दुरो नशत्। नृषत्परसदृतसत्व्योमसदब्जा गोजाऋतजा अत्रिजाऋतं बृहत्। रुचेत्वा समिच्छ्रवन्ति सवितोरथेनाः। अन्तर्हृदा मनसा पूयमानाः घृतस्य धारा अभिचाकशीमि। हिरण्ययो वेतसो मध्य आसाम्। तस्मिन् सुपर्णो मधुकृत्कुलायी भजन्नास्ते मधुदेवताभ्यः। तस्यासते हरयः सप्ततीरे स्वधान्दुहानाममृतस्य धारा। य इमं त्रिसुवर्णमयाचितं ब्राह्मणाय दद्यात्। वीरहत्यां वा एते घ्नन्ति। ये ब्राह्मणास्त्रिसुवर्णं पठन्ति ते सोमं प्राप्नुवन्ति। आसहस्रात् पङ्क्तिं पुनन्ति। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै। तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। श्रीगुरुभ्यो नमः। हरिः ॐ।